नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणः सारावल्यां चतुर्ग्रहयोगविषयनिरूपणमेव अत्राहं करोमि। अत्र केन्द्रग्रहाः आदित्यः, चन्द्रः, मङ्गलः, गुरुश्च भवति। येषां योगादिजातः नरः कीदृशः भवति इत्येव अस्मात् श्लोकात् अवगन्तुं शक्यते। प्रथमतः भवन्तः श्लोकं पठन्तु। धनवान् वनितानिन्द्यः तेजस्वी नीतिमान् विगतशोकः कर्मसमर्थो निपुणः शशिकुजगुरु भास्करै सहितः। अतः अस्य श्लोकस्य सारांशः एव वयं चर्चां कुर्मः। अत्र चतुर्ग्रहाणां योगे सूर्य चन्द्र कुज गुरूणां योगे जातः मनुजः सः कः भवति? सः धनवान् भवति, सः धनिकः भवति, सः सम्पन्नः भवति। धनमस्य अस्ति इति धनवान्, सः धनिकः भवति। पुनः सः वनितानिन्द्यः भवति, वनिताभिः निन्द्यः वनितानिन्द्यः। स्त्रियः अस्य ममतां न करोति, सः स्त्रीजनैः निन्द्यः भवति इत्यर्थः। सः वनिताविगर्हिता भवति इत्यर्थः। पुनः सः नीतिमान् भवति, नीतिः अस्य अस्ति इति नीतिमान्, सः नीतिशाली भवति इत्यर्थः। पुनः स्वयं जनः तेजस्वी भवति, तेजः अस्य अस्ति इति तेजस्वी, सः तेजोयुक्तः भवति। सः विगतशोकः भवति, विगतः शोकः यस्य सः विगतशोकः, सः शोकरहितः भवति इति अवगन्तुं शक्यते। पुनः सः कर्मसमर्थः भवति, सः कर्मसु स्वस्य कर्मसु समर्थः भवति, सः निपुणश्च भवति। अत्र निपुणः इत्यस्य सः नैपुण्यं प्रकटयति, अस्य कर्मे निपुणः भवति, नैपुण्यं प्रकटयति इत्यर्थः। धन्यवादः।